भूतप्रेतपिशाचादि दुष्टबाधानिवृत्तये बालरक्षां करिष्यामि हरिनामानुकीर्तनात् अव्यादजोङ्घ्रिमणिमां स्तवजान्वथोरु यज्ञोच्युतः कटितटं जठरं हयास्यः हृत्केशवस्त्वदुरयीश इनस्तु कण्ठम् विष्णुर्भुजं मुखमुरुक्रम ईश्वरः कम् चक्र्यग्रतः सह गतो हरिरस्तु पश्चात् त्वत्पार्श्वयोर्धनुरसि मधुभाजनश्च कोणेषु शङ्खः उरुगाय उपर्युपेन्द्रः तार्क्ष्यः क्षितौ हलधरः पुरुषः समन्तात् इन्द्रियाणि हृषीकेशः प्राणान्नारायणोऽवतु श्वेतद्वीपपतिश्चित्तं मनो योगीश्वरोऽवतु वृष्णिगर्भश्च ते बुद्धिम् आत्मानं भगवान् हरिः क्रीडन्तं पातु गोविन्दः शयानं पातु माधवः व्रजन्तमव्याद्वैकुण्ठ आसीनं त्वां श्रियः पतिः भुञ्जानं यज्ञभुक् पातु सर्वग्रहभयङ्करः डाकिन्यो यातु धान्यश्च कूष्माण्डायैर्भकग्रहाः भूतप्रेतपिशाचाश्च यक्षरक्षो विनायकाः कोटरा रेवती ज्येष्ठा पूतना मातृकादयः उन्मादाये ह्यपस्मारा देहप्राणेन्द्रियद्रुहः स्वप्नदृष्टा महोत्पाता वृद्धबालग्रहाश्च ये सर्वे नश्यन्तु ते विष्णोः नामग्रहणभीरवः।